ओम श्रीमद् भगवद् गीता अथ प्रथमो अध्यायः अर्जुन विषाद योग धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेता युयुत्सवः वामकः पांडवाश्चैव किं कुर्वत संजय संजय उवाच दृष्ट्वा तु पांडवानेकं व्यूढं दुर्योधनस्तदा आचार्यामुपसंगम्य राजा वचनम् अब्रवीत् पश्यतां पाण्डुपुत्राणाम् आचार्य महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमत अत्र शूरा महेश्वास इमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तीभोजश्च शैबश्च नरपुङ्गवः युधामन्योश्च विक्रान्त उत्तमोजश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टायै तन्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमीते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तैस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहरणः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागं वस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजन्यन् हर्षं कुरु वृद्ध पितामह सिंहनादं विनन्द्योच्चै शंखं दद्मौ प्रतापवान् तथा शङ्काश्च भैर्यश्च प्रणवाना कगोमुखा सहसैवाभ्यान्यन्त सा शब्दस्तु मुनो अभवत् तथा श्वेतैर्हरैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदत्मतुः पांचजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च शुघोषं मणिपुष्पकौ काशीयश्च परमेश्वासः शिखण्डी च महारथा दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदौ द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शङ्खान् दद्मु पृथक् पृथक् सह घोषो धातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैवं तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमहामहीपते सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता अर्जुन उवाच यावदेत्ता निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एते अत्र समागतः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो कुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुक्तः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यतान् समवेता कुरुनिति तत्र पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वसुरा सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षा स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया भीष्टो विषीदन्निद्धमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्णा युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डिवं संस्रते हस्तात्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव
नाचार्षेयो अनुपश्यामि हत्वा स्वजनमाहवे नाकांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थकाङ्क्षितं यो नो किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थकाङ्क्षितं नो राज्यं भोगा सुखानि च तायमे अवस्थिता युद्धे प्राणस्तेक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामह मातुला श्वसुरा पौत्रास्यालसम्बन्धनिस्तथा एतान् हन्तुमिच्छामि मातुला श्वसुरा पौत्रास्यालसम्बन्धनिस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नु मही कृते निहत्य धातराष्ट्रान्नः कापीति स्यार्जनार्दन पापमेवाशयेदस्मान् हत्वतानः तथायिनः तस्मान्नार्ह वयं हन्तुं धातराष्ट्रान्नः स बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यत्पेतेन पश्यन्ति लोभोपाहत चेतसः कुलक्षया कृतं दोषं मित्रद्रोहे च पातकं कथं न गेयमस्माभिः पापदस्मान्निवर्तितुं कुलक्षया कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवात्युत अधर्माभिभवात् कृष्ण प्रदूषन्ति कुलस्त्रिय श्रीषु दुष्टाशु वाश्नेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलग्नानां कुलस्य च पतन्ति पितरो हि येषां लुप्तपिण्डोदकक्रिया दोषैरेते कुलग्नानां वर्णशङ्करकारकै उत्साद्यन्ते जातिधर्मः कुलधर्माश्च शाश्वतः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत्महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि मामा प्रतीकारं शस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्य उपाविशत् विसृज स शरं चापम् शोकसंविघ्नमानसः अथ ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः हरिः ॐ।